पापं नाशयति प्रातरधीयानो रात्रिगं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो पविघ्नो भवति धर्मार्थिकाममोक्षं च विन्दति इदमधर्मशीर्षमसस्याय न धेयात् यो यदि मोहाध्यासति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तम तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनसनं जपति स विद्यावान् भवति इत्यथर्वणवाक्यां ब्रह्माद्यावरणं विद्या न भवेति कदाचनेति यो दूर्वाङ्कुरीर्यजति स वै श्रवणोपमो भवति यो लाजर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यासाज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणा समिग्राहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानाद्यां प्रतिमा सन्निधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषदा सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 हरि ओम।